रण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कां सोऽस्मिता हिरण्य प्राकारामात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्नां तामिहो श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वन्ये तपसोधि जातो वनस्पतिस्तव वृक्षोधिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसख कीर्तिश्च मणिना सः प्रादुर्भूतोऽस्मि राष्ट्रेस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मि नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्नृध मे गृहात् श्यां नित्यपुष्टां करिषिणी ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः अशूनां रूपमन्नस्य महि श्रीश्रयतां यशः कर्दमेन प्रजाभूता महि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपः सृजन्तु स्निग्धानि चिक्लितवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहम् श्रियम् पञ्चदशचञ्च श्रीकामस्सतं च पेत् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् శాంతి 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 అలాగే ఇలాంటి వీడియోస్ మీకు మరిన్ని కావాలి అంటే మీ అందరికీ తెలుసు కదా కేవలం మన ఛానల్ని మీరు చూడడం మాత్రమే కాకుండా పాటలు సంగీతం స్తోత్రాలు ఇవన్నీ ఇష్టమున్న ప్రతి ఒక్కరికి కూడా షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్ ఐకాన్ని క్లిక్ చేయండి తర్వాతి వీడియోలో మరొక చక్కటి పాటతో మళ్ళీ తిరిగి కలుసుకుందాం